श्री महालक्ष्मी कवच। ओम अस्य श्री महालक्ष्मी कवच मंत्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इंद्र उवाच समस्त कवचानां तो तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते। श्री गुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्म उवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषेषु विशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कंठं वैकुंठवासिनी स्कंधौ मे जानकी पातु भुजौ भार्गवनंदिनी बाहौ दौ द्रविणी पातु करौ हरिवरांगना वक्षः पातु च श्रीर्देवी हृदयं हरिसुंदरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चंद्रसोदरी इंदिरा पातु जंघे मे पादौ भक्त नमस्कृता नखान् तेजस्विनी पातु सर्वांगं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियं ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये। कवचेनावृतांगनां जनानां जयदा सदा मातेव सर्वसुखदा भवत्वमरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम त्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्री सरस्वती कवचम् शृणुवत्स प्रवक्ष्यामि कवचं सर्वकामदं श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वैरासमण्डले अतीव गोपनीयं च कल्पवृक्ष समं परम् अश्रुताद्भुतमन्त्राणां समूहश्च समन्वितं यद्धृत्वा पठनात् ब्रह्मन् बुद्धिमाश्च बृहस्पतिः यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः पठनात् धारणात् गामि कवीन्द्रो वाल्मीको मुनिः स्वयंभुवो मनुश्चैव यद्धृत्वा सार्वपूजितः कणादो गौतमः कण्वः पाणिनिः शकटायनः ग्रन्थं चकार यद्धृत्वा दक्षः कात्यायन स्वयं धृत्वा वेद विभागं च पुराणान्यखिलानि च चकार लीला मात्रेण कृष्णद्वैपायनः स्वयं शाताथ पश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनात् ग्रन्थं याज्ञवल्क्यश्चकारसः ऋष्यशृङ्गो भरद्वाजश्चास्तीरो देवलस्थला जयगेशव्योऽथ जाबालिर्यद्धृत्वा सर्वपूजितः कवचस्यास्य विप्रेन्द्र ऋषिरेष प्रजापतिः स्वयं बृहस्पतिश्छन्दो देवो रासेश्वरः प्रभुः सर्वतत्त्वपरिज्ञाने सर्वार्थेऽपि च साधने कवितासु च सर्वासु विनियोगः प्रकीर्तितः। ओम ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः श्रीं वाग्देवतायै स्वाहा भालं मे सर्वदावतु ओम सरस्वते स्वाहेति स्तोत्रं पातु निरन्तरम् ओम श्रीं ह्रीं भारते स्वाहा नेत्रियुग्मं सदावतु ओम ह्रीं वाग्वादिन्ये स्वाहा नासां मे सर्वदोवतु ह्रीं विद्याधिष्ठात्रि देव्ये स्वाहा स्तोत्रं सदावतु ओम श्रीं ह्रीं बाह्ये स्वाहेति दन्तपङ्क्ति सदावतु एमित्येकाक्षरो मन्त्रो मम कंठं सदावतु ओम श्रीं ह्रीं पातु मे ग्रीवां स्कन्दं मे श्रीं सदावतु श्रीं विद्याधिष्ठात्रि देव्ये स्वाहा वक्ष सदावतु ओम ह्रीं विद्यास्वरूपाय स्वाहा मे पातु नाभिकाम् ओम ह्रीं क्लीं वाण्ये स्वाहेति मम पृष्ठं सदावतु ओम सर्ववर्णात्मिकायै पादयुग्मं सदावतु ओम वागधिष्ठात्रि देव्ये सर्वांगं मे सदावतु ओम सर्वकंठवासिन्ये स्वाहा प्रच्यां सदावतु ओम ह्रीं जिह्वाग्रवासिन्ये स्वाहाग्निदिशि रक्षतु ओम ऐं ह्रीं श्रीं सरस्वत्यै बुधजनन्ये स्वाहा सततं मंत्रराजोऽयं दक्षिणे मां सदावतु ओम ह्रीं श्रीं त्र्यक्षरो मंत्रो नैऋत्यां मे सदावतु कविजिह्वाग्रवासिन्ये स्वाहा मां वारुणेवतु ओम सदंबकाये स्वाहा वायव्ये मां सदावतु ओम गद्यपद्यवासिन्ये स्वाहा मामुत्तरेवतु
ओम सर्वशास्त्रवासिन्ये स्वाहेशान्यां सदावतु। ओम ह्रीं सर्वपूजितायै स्वाहा चोर्दं सदावतु। ओम ह्रीं पुस्तकवासिन्ये स्वाहा धूमां सदावतु। ओम ग्रंथबीजरूपायै स्वाहा मां सर्वतोवतु। इति ते कथितं विप्र सर्वमन्त्राघ विग्रहम् इदं विश्वजयं नाम कवचं ब्रह्मारूपकम्। पुरा श्रुतं धर्मवक्त्रात् पर्वते गन्धान्मदे तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्च्य विधिवद् वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवद भूमौ कवचं धारयेत् सुधीः। पंचलक्ष जपेनेव सिद्धं तो कवचं भवेत्। यदि स्यात् सिद्ध कवचो बृहस्पति समो भवेत्। महावाग्मी कवीन्द्रश्च त्रैलोक्य विजयी भवेत्। शक्नोति सर्वं जेतुं स कवचस्य प्रभावतः। इदं ते कण्वा शाखोक्तं कथितं कवचं मुने। स्तोत्रं पूजा विधानं च ध्यानं वै वन्दनं तथा। श्रीछिन्नमस्ता कवचं देव्युवाच कथिताश्छिन्नमस्ताया या विद्यासु गोपिताः। त्वया नाथेन जीवेश श्रुताश्चाधिगता मया। इदानीं श्रोतुमिच्छामि कवचं सर्वसूचितं। त्रैलोक्यविजयं नाम कृपया कथ्यतां प्रभो। भैरव उवाच शृणु वक्ष्यामि देवेशे सर्वदेव नमस्कृते। त्रैलोक्यविजयं नाम कवचं सर्वमोहनं। सर्वविद्यामयं साक्षात् सुरात् सुरविजयप्रदम्। धारणात् पठनादेशस्त्रैलोक्य विजये भवुः। ब्रह्मा नारायणो रुद्रो धारणात् पठनाद्यतः। कर्ता पाता च संहर्ता भूनानां सुरेश्वरी। न देयं परिशिष्येभ्यो भक्तेभ्योऽपि शेषतः। देयं शिष्याय भक्ताय प्राणेभ्योऽप्यधिकाय च। देव्याश्च छिन्नमस्तायाः कवचस्य च भैरवः। ऋषिस्तु स्याद्विराट छन्दो देवता छिन्नमस्तका। त्रैलोक्य विजये मुक्ता विनियोगः प्रकीर्तितः। हुंकारो मे शिरः पातु छिन्नमस्ता बलप्रदा। ह्रां ह्रूं ऐं त्र्यक्षरी पातु भालं वक्त्रं दिगंबरा। श्रीं ह्रीं ह्रूं ऐं दृशो पातु मुंडं कर्तिधरापि च। सा विद्या प्रणवाद्यन्ता श्रुतियुग्मं सदावतु। वज्रवैरोचनीये हुं फट स्वाहा च ध्रुवादिका। घ्राणं पातु छिन्नमस्ता मुंडकत्रिविधारिणी। श्रीमाया कूर्च वाग्बीजैर् वज्रवैरोचनी हनूं। ह्रूं फट स्वाहा महाविद्या षोडशी ब्रह्मरूपिणी। स्वापर्ष्वणे वर्णिनी चाश्रीधारां पाययति मुदा। वदनं सर्वदा पातो छिन्नमस्ता स्वशक्तिका। मुंडकर्त्रिधरासक्ता साधकाभीष्टदायिनी। वर्णिनी डाकिनी युक्ता सापि मामाभितोवतु। रामाद्या पातु जिह्वां च लज्जाद्या पातु कण्ठकम्। ऊर्चाद्या हृदयं पातु वागाद्यास्तनयुग्मकम्। रमया पुटिता विद्या पार्श्वो पातु सुरेश्वरी। मायया पुटिता पातु नाभिदेशे दिगंबरा। कूर्चेण पुटिता देवी पृष्ठदेशे सदावतु। वाग्बीज पुटिता चैषा मध्यम पातु सशक्तिका। ईश्वरी कूर्च वाग्बीजैर्वज्रवैरोचनी हनूं। हुं फट स्वाहा महाविद्या कोटि सूर्य समप्रभा। छिन्नमस्ता सदा पाया दुर्युग्मं सशक्तिका। ह्रीं ह्रूं वर्णिनी जानुं श्रीं ह्रीं च डाकिनी पदं। सर्वविद्या स्थिता नित्या सर्वांगं मे सदावतु। प्राच्यां पायादे कलिंगा योगिनी पावकेवतु। डाकिनी दक्षिणे पातु श्री महाभैरवी च मां। नैऋत्यां सततं पातु भैरवी पश्चिमोवतु। इंद्राणी पातु वायव्ये सितांगे पातु चोत्तरे। संहारिणी सदा पातु शिवकोणे सकर्त्रिका। इत्यष्टशक्तयः पान्तु दिग्विदिक्षु सकर्त्रिकाः। क्रीं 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 पातु सा पूर्वं। ह्रीं ह्रीं मां पातु पावके। ह्रूं ह्रूं मां दक्षिणे पातु दक्षिणे कालिकावतु। क्रीं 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 चैव नैऋत्यां ह्रीं ह्रीं च पश्चिमेवतु। ह्रूं ह्रूं पातु मरुत्कोणे स्वाहा पातु सदोत्तरे। महाकाली खड्गहस्तारक्षः कोणे सदावतु। तारो मायावधुः कूर्चं फटकारो यं महामनुः। खड्गकर्त्रिधरा तारा चोर्ध्वदेशं सदावतु। ह्रीं स्त्रीं हुं फट च पाताले मां पातु चैकजटा सती। तारा तु सहिता खेव्यान् महानील सरस्वती। इति ते कथितं देव्याः कवचं मन्त्रविग्रहं। यद्धृत्वा पठनान् भीमः क्रोधाख्यो भैरवः स्मृतः। सुरासुरमुनीन्द्राणां कर्ता हर्ता भवेत् स्वयं। यस्याज्ञया मधुमती याति सा साधकालयम्। भूतिन्याद्याश्च डाकिन्यो यक्षिण्याद्याश्च खेचराः।
आज्ञां गृह्णन्ति तास्तस्य कवचस्य प्रसादतः एतदेवं परं ब्रह्म कवचं मन्मुखोदितं देवीमभ्यर्च्य गन्धाद्यैर्मूले नैव पठेत् सकृत संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात् पूर्जे विलिखितं चैतद् गुटिकां काञ्चन स्थितां धारयेत् दक्षिणे बाहौ कंठे वा यदि वान्यतः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्यं वशमानयेत् तस्य गेहे वसे लक्ष्मीर्वाणी च वदनाम्बुजे ब्रह्मास्त्रादीनि शास्त्राणि तद्गात्रे यान्ति सौम्यताम् इदं कवचमज्ञात्वा यो भजेच्छिन्नमस्तकां सोऽपि शस्त्रप्रहारेण मृत्युमाप्नोति सत्वरम्। ॐ अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः। इन्द्र उवाच समस्तकवचानां तो तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते। श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं। ब्रह्म उवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषेषु विशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कंठम वैकुंठवासिनी स्कंधौ मे जानकी पातु भुजौ भार्गवनंदिनी बाहौ दौद्रविणी पातु करौ हरिवरांगना वक्षः पातु च श्रीर्देवी हृदयं हरिसुंदरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चंद्रसोदरी इंदिरा पातु जंघे मे पादौ भक्त नमस्कृता नखान् तेजस्विनी पातु सर्वांगं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियं ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृतांगनां जनानां जयदा सदा मातेव सर्वसुखदा भवत्वमरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नाम त्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्री सरस्वती कवचम् शृणुवत्स प्रवक्ष्यामि कवचं सर्वकामदं श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वैरासमण्डले अतीव गोपनीयं च कल्पवृक्ष समं परम् अश्रुताद्भुतमन्त्राणां समूहैश्च समन्वितं यद्धृत्वा पठनात् ब्रह्मन् बुद्धिमाश्च बृहस्पतिः यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः पठनात् धारणात् गामी कवीन्द्रो वाल्मीको मुनिः स्वयंभुवो मनुश्चैव यद्धृत्वा सार्वपूजितः कणादो गौतमः कण्वः पाणिनिः शकटायनः ग्रन्थं चकार यद्धृत्वा दक्षः कात्यायन स्वयं धृत्वा वेद विभागं च पुराणान्यखिलानि च चकार लीलामात्रेण कृष्णद्वैपायनः स्वयं शातातपश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनात् ग्रन्थं याज्ञवल्क्यश्चकारसः ऋष्यशृङ्गो भरद्वाजश्चास्तीरो देवलस्थला जयगेशव्योऽथ जाबालिर्यद्धृत्वा सर्वपूजितः कवचस्यास्य विप्रेन्द्र ऋषिरेष प्रजापतिः स्वयं बृहस्पतिश्छन्दो देवो रासेश्वरः प्रभुः सर्वतत्त्वपरिज्ञाने सर्वार्थेऽपि च साधने कवितासु च सर्वासु विनियोगः प्रकीर्तितः। ओम ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः श्रीं वाग्देवतायै स्वाहा भालं मे सर्वदावतु ओम सरस्वते स्वाहेति स्तोत्रं पातु निरन्तरम् ओम श्रीं ह्रीं भारते स्वाहा नेत्रियुग्मं सदावतु ओम ह्रीं वाग्वादिन्ये स्वाहा नासां मे सर्वदोवतु ह्रीं विद्याधिष्ठात्रि देव्ये स्वाहा स्तोत्रं सदावतु ओम श्रीं ह्रीं बाह्ये स्वाहेति दन्तपङ्क्ति सदावतु एमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु ओम श्रीं ह्रीं पातु मे ग्रीवां स्कन्दं मे श्रीं सदावतु श्रीं विद्याधिष्ठात्रि देव्ये स्वाहा वक्ष सदावतु
ओम ह्रीं विद्यास्वरूपाय स्वाहा मे पातु नाभिकाम्। ओम ह्रीं क्लीं वाण्ये स्वाहेति मम पृष्ठं सदावतु। ओम सर्ववर्णात्मिकायै पादयुग्मं सदावतु। ओम वागधिष्ठात्रिदेव्ये सर्वांगं मे सदावतु। ओम सर्वकंठवासिन्ये स्वाहा प्रच्यां सदावतु। ओम ह्रीं जिह्वाग्रवासिन्ये स्वाहाग्निदिशि रक्षतु। ओम ऐं ह्रीं श्रीं सरस्वत्यै बुधजनन्ये स्वाहा सततं मंत्रराजोऽयं दक्षिणे मां सदावतु। ओम ह्रीं श्रीं त्र्यक्षरो मंत्रो नैऋत्यां मे सदावतु। कविजिह्वाग्रवासिन्ये स्वाहा मां वारुणेवतु। ओम सदंबकाये स्वाहा वायव्ये मां सदावतु। ओम गद्यपद्यवासिन्ये स्वाहा मां उत्तरेवतु। ओम सर्वशास्त्रवासिन्ये स्वाहेशान्यां सदावतु। ओम ह्रीं सर्वपूजितायै स्वाहा चोर्दं सदावतु। ओम ह्रीं पुस्तकवासिन्ये स्वाहा धो मां सदावतु। ओम ग्रंथबीजरूपायै स्वाहा मां सर्वतोवतु। इति ते कथितं विप्रा सर्वमन्त्राघ विग्रहम् इदं विश्वजयं नाम कवचं ब्रह्मारूपकम्। पुरा श्रुतं धर्मवक्त्रात् पर्वते गन्धान्मदे तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्च्य विधिवद् वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवद भूमौ कवचं धारयेत् सुधीः। पंचलक्ष जपेनेव सिद्धं तो कवचं भवेत्। यदि स्यात् सिद्ध कवचो बृहस्पति समो भवेत्। महावाग्मी कवीन्द्रश्च त्रैलोक्य विजयी भवेत्। शक्नोति सर्वं जेतुं स कवचस्य प्रभावतः। इदं ते कण्वा शाखोक्तं कथितं कवचं मुने। स्तोत्रं पूजा विधानं च ध्यानं वै वन्दनं तथा। श्री छिन्नमस्ता कवच देव्युवाच कथिताश्छिन्नमस्ताया या विद्यासु गोपिताः। त्वया नाथेन जीवेश श्रुताश्चाधिगता मया। इदानीं श्रोतुमिच्छामि कवचं सर्वसूचितं। त्रैलोक्य विजयं नाम कृपया कथ्यतां प्रभो। भैरव उवाच शृणु वक्ष्यामि देवेशे सर्वदेव नमस्कृते। त्रैलोक्य विजयं नाम कवचं सर्वमोहनं। सर्वविद्यामयं साक्षात् सुरात् सुरविजयप्रदम्। धारणात् पठनादेशस्त्रैलोक्य विजये भवुः। ब्रह्मा नारायणो रुद्रो धारणात् पठनाद्यतः। कर्ता पाता च संहर्ता भूनानां सुरेश्वरी। न देयं परिशिष्येभ्यो भक्तेभ्योऽपि शेषतः। देयं शिष्याय भक्ताय प्राणेभ्योऽप्यधिकाय च। देव्याश्च छिन्नमस्तायाः कवचस्य च भैरवः। ऋषिस्तु स्याद्विराट छन्दो देवता छिन्नमस्तका। त्रैलोक्य विजये मुक्ता विनियोगः प्रकीर्तितः। हुंकारो मे शिरः पातु छिन्नमस्ता बलप्रदा। ह्रां ह्रूं ऐं त्र्यक्षरी पातु भालं वक्त्रं दिगंबरा। श्रीं ह्रीं ह्रूं ऐं दृशौ पातु मुंडं कर्तिधरापि च। सा विद्या प्रणवाद्यन्ता श्रुतियुग्मं सदावतु। वज्रवैरोचनीये हुं फट स्वाहा च ध्रुवादिका। घ्राणं पातु छिन्नमस्ता मुंडकत्री विधारिणी। श्रीमाया कूर्च वाग्वीजैर् वज्रवैरोचनी हनूं। ह्रूं फट स्वाहा महाविद्या षोडशी ब्रह्मरूपिणी। स्वापर्ष्वणे वर्णिनी चा श्रीधारां पाययति मुदा। वदनं सर्वदा पातो छिन्नमस्ता स्वशक्तिका। मुंडकर्त्रिधरासक्ता साधकाभीष्टदायिनी। वर्णिनी डाकिनी युक्ता सापि मामाभितोवतु। रामाद्या पातु जिह्वां च लज्जाद्या पातु कंठकम्। ऊर्चाद्या हृदयं पातु वागाद्यास्तनयुग्मकम्। रमया पुटिता विद्या पार्श्वो पातु सुरेश्वरी। मायया पुटिता पातु नाभिदेशे दिगंबरा। कूर्चेण पुटिता देवी पृष्ठदेशे सदावतु। वाग्बीज पुटिता चैषा मध्यम पातु सशक्तिका। ईश्वरी कूर्च वाग्बीजैर्वज्रवैरोचनी हनूं। हुं फट स्वाहा महाविद्या कोटि सूर्य समप्रभा। छिन्नमस्ता सदा पाया दुर्युग्मं सशक्तिका। ह्रीं ह्रूं वर्णनी जानुं श्रीं ह्रीं च डाकिनी पदं। सर्वविद्या स्थिता नित्या सर्वांगं मे सदावतु। प्राच्यां पायादे कलिंगा योगिनी पावकेवतु। डाकिनी दक्षिणे पातु श्री महाभैरवी च मां। नैऋत्यां सततं पातु भैरवी पश्चिमोवतु। इंद्राणी पातु वायव्ये सितांगे पातु चोत्तरे। संहारिणी सदा पातु शिवकोणे सकर्त्रिका। इत्यष्टशक्तयः पान्तु दिग्विदिक्षु सकर्त्रिकाः। क्रीं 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 पातु सा पूर्वं। ह्रीं ह्रीं मां पातु पावके। ह्रूं ह्रूं मां दक्षिणे पातु दक्षिणे कालिकावतु।
क्रीं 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 चैव नैऋत्यां ह्रीं ह्रीं च पश्चिमेवतु ह्रूं ह्रूं पातु मरुत्कोणे स्वाहा पातु सदोत्तरे महाकाली खड्गहस्ता रक्षः कोणे सदावतु तारो मायावधुः कूर्चं फटकारो यं महामनुः खड्गकर्त्री धरा तारा चोर्ध्वदेशं सदावतु ह्रीं स्त्रीं हुं फट् च पाताले मां पातु चैकजटा सती तारा तु सहिता खेव्यान् महानील सरस्वती इति ते कथितं देव्याः कवचं मन्त्रविग्रहं यद्धृत्वा पठनान् भीमः क्रोधाख्यो भैरवः स्मृतः सुरासुरमुनीन्द्राणां कर्ता हर्ता भवेत् स्वयं यस्याज्ञया मधुमती याति सा साधकालयम् भूतिन्याद्याच्च डाकिन्यो यक्षिण्याद्याश्च खेचराः आज्ञां गृह्णन्ति तास्तस्य कवचस्य प्रसादतः एतदेवं परं ब्रह्म कवचं मन्मुखोदितं देवीमभ्यर्च्य गन्धाद्यैर्मूले नैव पठेत् सकृत संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात् ऊर्जे विलिखितं चैतद् गुटिकां काञ्चन स्थितां धारयेत् दक्षिणे बाहो कण्ठे वा यदि वान्यतः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्यं वशमानयेत् तस्य गेहे वसे लक्ष्मीर्वाणी च वदनाम्बुजे ब्रह्मास्त्रादीनि शास्त्राणि तद्गात्रे यान्ति सौम्यताम् इदं कवचमज्ञात्वा यो भजेच्छिन्नमस्तकां सोऽपि शस्त्रप्रहारेण मृत्युमाप्नोति सत्वरम् ॐ अस्य श्रीमहालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः इन्द्र उवाच समस्तकवचानां तो तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्म उवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषेषु विशालाक्षी श्रवणे सागराम्बुजा प्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कंठम वैकुंठवासिनी स्कंधौ मे जानकी पातु भुजौ भार्गवनंदिनी बाहु द्रविणी पातु करौ हरिवरांगना वक्षः पातु च श्रीर्देवी हृदयं हरिसुंदरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चंद्रसोदरी इंदिरा पातु जंघे मे पादौ भक्त नमस्कृता नखान् तेजस्विनी पातु सर्वांगं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियं ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृतांगनां जनानां जयदा सदा मातेव सर्वसुखदा भवत्वमरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्री सरस्वती कवचम् शृणुवत्स प्रवक्ष्यामि कवचं सर्वकामदं श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वैरासमण्डले अतीव गोपनीयं च कल्पवृक्ष समं परम् अश्रुताद्भुतमन्त्राणां समूहैश्च समुन्मितं यद्धृत्वा पठनात् ब्रह्मन् बुद्धिमाश्च बृहस्पतिः यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः पठनात् धारणात् गामि कवीन्द्रो वाल्मीको मुनिः स्वयंभुवो मनुश्चैव यद्धृत्वा सार्वपूजितः कणादो गौतमः कण्वः पाणिनिः शकटायनः ग्रन्थं चकार यद्धृत्वा दक्षः कात्यायन स्वयं धृत्वा वेद विभागं च पुराणान्यखिलानि च चकार लीला मात्रेण कृष्णद्वैपायनः स्वयं शातातपश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनात् ग्रन्थं याज्ञवल्क्यश्चकारसः ऋष्यशृङ्गो भरद्वाजश्चास्तीरो देवलस्थला जयगेशव्योऽथ जाबालिर्यद्धृत्वा सर्वपूजितः कवचस्यास्य विप्रेन्द्र ऋषिरेष प्रजापतिः स्वयं बृहस्पतिश्छन्दो देवो रासेश्वरः प्रभुः सर्वतत्त्वपरिज्ञाने सर्वार्थेऽपि च साधने कवितासु च सर्वासु विनियोगः प्रकीर्तितः ओम ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः
श्रीं वाग्देवतायै स्वाहा भालं मे सर्वदावतु। ओम सरस्वते स्वाहेति स्तोत्रं पातु निरन्तरम्। ओम श्रीं ह्रीं भारते स्वाहा नेत्रियुग्मं सदावतु। ओम ह्रीं वाग्वादिन्ये स्वाहा नासां मे सर्वदोवतु। ह्रीं विद्याधिष्ठात्रि देव्ये स्वाहा स्तोत्रं सदावतु। ओम श्रीं ह्रीं बाह्ये स्वाहेति दन्तपङ्क्ति सदावतु। एमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु। ओम श्रीं ह्रीं पातु मे ग्रीवां स्कन्दं मे श्रीं सदावतु। श्रीं विद्याधिष्ठात्रि देव्ये स्वाहा वक्ष सदावतु। ओम ह्रीं विद्यास्वरूपाय स्वाहा मे पातु नाभिकाम्। ओम ह्रीं क्लीं वाण्ये स्वाहेति मम पृष्ठं सदावतु। ओम सर्ववर्णात्मिकायै पादयुग्मं सदावतु। ओम वागधिष्ठात्रि देव्ये सर्वांगं मे सदावतु। ओम सर्वकंठवासिन्ये स्वाहा प्रच्यां सदावतु। ओम ह्रीं जिह्वाग्रवासिन्ये स्वाहाग्निदिशि रक्षतु। ओम ऐं ह्रीं श्रीं सरस्वत्यै बुधजनन्ये स्वाहा सततं मंत्रराजोऽयं दक्षिणे मां सदावतु। ओम ह्रीं श्रीं त्र्यक्षरो मन्त्रो नैऋत्यां मे सदावतु। कविजिह्वाग्रवासिन्ये स्वाहा मां वारुणेवतु। ओम सदम्बकायै स्वाहा वायव्ये मां सदावतु। ओम गद्यपद्यवासिन्ये स्वाहा मामुत्तरेवतु। ओम सर्वशास्त्रवासिन्ये स्वाहेशान्यां सदावतु। ओम ह्रीं सर्वपूजितायै स्वाहा चोर्दं सदावतु। ओम ह्रीं पुस्तकवासिन्ये स्वाहा धूमां सदावतु। ओम ग्रन्थबीजरूपायै स्वाहा मां सर्वतोवतु। इति ते कथितं विप्रा सर्वमन्त्राघविग्रहम् इदं विश्वजयं नाम कवचं ब्रह्मारूपकम्। पुरा श्रुतं धर्मवक्त्रात् पर्वते गन्धान्मदे तव स्नेहान् मयाख्यातं प्रवक्तव्यं न कस्यचित्। गुरुमभ्यर्च्य विधिवद् वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवद भूमौ कवचं धारयेत् सुधीः। पंचलक्ष जपेनेव सिद्धं तो कवचं भवेत्। यदि स्यात् सिद्ध कवचो बृहस्पति समो भवेत्। महावाग्मी कवीन्द्रश्च त्रैलोक्य विजयी भवेत्। शक्नोति सर्वं जेतुं स कवचस्य प्रभावतः। इदं ते कण्वा शाखोक्तं कथितं कवचं मुने। स्तोत्रं पूजा विधानं च ध्यानं वै वन्दनं तथा। श्रीछिन्नमस्ता कवच देव्युवाच कथिताश्छिन्नमस्ताया या विद्यासु गोपिताः। त्वया नाथेन जीवेश श्रुताश्चाधिगता मया। इदानीं श्रोतुमिच्छामि कवचं सर्वसूचितं। त्रैलोक्यविजयं नाम कृपया कथ्यतां प्रभो। भैरव उवाच शृणु वक्ष्यामि देवेशे सर्वदेव नमस्कृते। त्रैलोक्यविजयं नाम कवचं सर्वमोहनं। सर्वविद्यामयं साक्षात् सुरासुरविजयप्रदम्। धारणात् पठनादेशस्त्रैलोक्य विजयी भवुः। ब्रह्मा नारायणो रुद्रो धारणात् पठनाद्यतः। कर्ता पाता च संहर्ता भूनानां सुरेश्वरी। न देयं परिशिष्येभ्यो भक्तेभ्योऽपि शेषतः। देयं शिष्याय भक्ताय प्राणेभ्योऽप्यधिकाय च। देव्याश्च छिन्नमस्तायाः कवचस्य च भैरवः। ऋषिस्तु स्याद्विराट छन्दो देवता छिन्नमस्तका। त्रैलोक्य विजये मुक्ता विनियोगः प्रकीर्तितः। हुंकारो मे शिरः पातु छिन्नमस्ता बलप्रदा। ह्रां ह्रूं ऐं त्र्यक्षरी पातु भालं वक्त्रं दिगंबरा। श्रीं ह्रीं ह्रूं ऐं दृशौ पातु मुंडं कर्तिधरापि च। सा विद्या प्रणवाद्यन्ता श्रुतियुग्मं सदावतु। वज्रवैरोचनीये हुं फट स्वाहा च ध्रुवादिका। घ्राणं पातु छिन्नमस्ता मुंडकत्री विधारिणी। श्रीमाया कूर्च वाग्बीजैर् वज्रवैरोचनी हनूं। ह्रूं फट स्वाहा महाविद्या षोडशी ब्रह्मरूपिणी। स्वापर्ष्वणे वर्णिनी चा श्रीधारां पाययति मुदा। वदनं सर्वदा पातो छिन्नमस्ता स्वशक्तिका। मुंडकर्त्रिधरासक्ता साधकाभीष्टदायिनी। वर्णिनी डाकिनी युक्ता सापि मामाभितोवतु। रामाद्या पातु जिह्वां च लज्जाद्या पातु कंठकम्। कूर्चाद्या हृदयं पातु वागाद्यास्तनयुग्मकम्। रमया पुटिता विद्या पार्श्वो पातु सुरेश्वरी। मायया पुटिता पातु नाभिदेशे दिगंबरा। कूर्चेण पुटिता देवी पृष्ठदेशे सदावतु। वाग्बीज पुटिता चैषा मध्यम पातु सशक्तिका। ईश्वरे कूर्च वाग्बीजैर्वज्रवैरोचनी हनूं।
हुं फट स्वाहा महाविद्या कोटि सूर्य समप्रभा छिन्नमस्ता सदा पाया दुर्युग्मं सशक्तिका ह्रीं ह्रों वर्णनी जानुं श्रीं ह्रीं च डाकिनी पदं सर्वविद्या स्थिता नित्या सर्वांगं मे सदावतु प्राच्यां पायादे कलिंगा योगिनी पावकेवतु डाकिनी दक्षिणे पातु श्री महाभैरवी च मां नैऋत्यां सततं पातु भैरवी पश्चिमोवतु इंद्राणी पातु वायव्ये सितांगे पातु चोत्तरे संहारिणी सदा पातु शिवकोणे सकर्त्रिका इत्यष्टशक्तयः पान्तु दिग्विदिक्षु सकर्त्रिकाः क्रीं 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 पातु सा पूर्वं ह्रीं ह्रीं मां पातु पावके ह्रों ह्रों मां दक्षिणे पातु दक्षिणे कालिकावतु क्रीं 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 चैव नैऋत्यां ह्रीं ह्रीं च पश्चिमेवतु ह्रों ह्रों पातु मरुत्कोणे स्वाहा पातु सदोत्तरे महाकाली खड्गहस्तारक्षः कोणे सदावतु तारो मायावधुः कूर्चं फटकारो यं महामनुः खड्गकर्त्रीधरा तारा चोर्ध्वदेशं सदावतु ह्रीं स्त्रीं हुं फट् च पाताले मां पातु चैकजटा सती तारा तु सहिता खेव्यान् महानील सरस्वती इति ते कथितं देव्याः कवचं मन्त्रविग्रहं यद्धृत्वा पठनान् भीमः क्रोधाख्यो भैरवः स्मृतः सुरासुरमुनीन्द्राणां कर्ता हर्ता भवेत् स्वयं यस्याज्ञया मधुमती याति सा साधकालयं भूतिन्याद्याच्च डाकिन्यो यक्षिण्याद्याश्च खेचराः आज्ञां गृह्णन्ति तास्तस्य कवचस्य प्रसादतः एतदेवं परं ब्रह्म कवचं मन्मुखोदितं देवीमभ्यर्च्य गन्धाद्यैर्मूले नैव पठेत् सकृत संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात् ऊर्जे विलिखितं चैतद् गुटिकां काञ्चन स्थितां धारयेत् दक्षिणे बाहो कण्ठे वा यदि वान्यतः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्यं वशमानयेत् तस्य गेहे वसेत् लक्ष्मीर्वाणी च वदनाम्बुजे ब्रह्मास्त्रादीनि शास्त्राणि तद्गात्रे यान्ति सौम्यताम् इदं कवचमज्ञात्वा यो भजेच्छिन्नमस्तकां सोऽपि शस्त्रप्रहारेण मृत्युमाप्नोति सत्वरम् ॐ अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः इन्द्र उवाच समस्तकवचानां तु तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्म उवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषेषु विशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कण्ठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जंघे मे पादौ भक्त नमस्कृता नखान् तेजस्विनी पातु सर्वांगं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियं ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भवत्वमरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्री सरस्वती कवचम् शृणुवत्स प्रवक्ष्यामि कवचं सर्वकामदं श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वैरासमण्डले अतीव गोपनीयं च कल्पवृक्ष समं परम् अश्रुताद्भुतमन्त्राणां समूहैश्च समन्वितं यद्धृत्वा पठनात् ब्रह्मन् बुद्धिमाश्च बृहस्पतिः यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः पठनात् धारणाद्गामी कवीन्द्रो वाल्मीको मुनिः स्वयंभुवो मनुश्चैव यद्धृत्वा सार्वपूजितः कणादो गौतमः कण्वः पाणिनिः शकटायनः ग्रन्थमचकार यद्धृत्वा दक्षः कात्यायन स्वयं
धृत्वा वेद विभागं च पुराणान्यखिलानि च चकार लीला मात्रेण कृष्ण द्वैपायनः स्वयं शातातपश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनात् ग्रन्थं याज्ञवल्क्यश्चकारसः ऋष्यशृङ्गो भरद्वाजश्चास्तीरो देवलस्थला जयगेशव्योऽथ जाबालिर्यद्धृत्वा सर्वपूजितः कवचस्यास्य विप्रेन्द्र ऋषिरेष प्रजापतिः स्वयं बृहस्पतिश्छन्दो देवो रासेश्वरः प्रभुः सर्वतत्त्वपरिज्ञाने सर्वार्थेऽपि च साधने कवितासु च सर्वासु विनियोगः प्रकीर्तितः ॐ ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः श्रीं वाग्देवतायै स्वाहा भालं मे सर्वदावतु ॐ सरस्वते स्वाहेति स्तोत्रं पातु निरन्तरम् ॐ श्रीं ह्रीं भारते स्वाहा नेत्रियुग्मं सदावतु ॐ ह्रीं वाग्वादिन्ये स्वाहा नासां मे सर्वदोवतु ह्रीं विद्याधिष्ठात्रिदेव्ये स्वाहा स्तोत्रं सदावतु ॐ श्रीं ह्रीं बाह्ये स्वाहेति दन्तपङ्क्ति सदावतु एमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु ॐ श्रीं ह्रीं पातु मे ग्रीवां स्कन्दं मे श्रीं सदावतु श्रीं विद्याधिष्ठात्रिदेव्ये स्वाहा वक्ष सदावतु ॐ ह्रीं विद्यास्वरूपाय स्वाहा मे पातु नाभिकाम् ॐ ह्रीं क्लीं वाण्ये स्वाहेति मम पृष्ठं सदावतु ॐ सर्ववर्णात्मिकायै पादयुग्मं सदावतु ॐ वागधिष्ठात्रिदेव्ये सर्वाङ्गं मे सदावतु ॐ सर्वकण्ठवासिन्ये स्वाहा प्रच्यां सदावतु ॐ ह्रीं जिह्वाग्रवासिन्ये स्वाहाग्निदिशि रक्षतु ॐ ऐं ह्रीं श्रीं सरस्वत्यै बुधजनन्ये स्वाहा सततं मन्त्रराजोऽयं दक्षिणे मां सदावतु ॐ ह्रीं श्रीं त्र्यक्षरो मन्त्रो नैऋत्यां मे सदावतु कविजिह्वाग्रवासिन्ये स्वाहा मां वारुणेवतु ॐ सदम्बकायै स्वाहा वायव्ये मां सदावतु ॐ गद्यपद्यवासिन्ये स्वाहा मामुत्तरेवतु ॐ सर्वशास्त्रवासिन्ये स्वाहेशान्यां सदावतु ॐ ह्रीं सर्वपूजितायै स्वाहा चोर्दं सदावतु ॐ ह्रीं पुस्तकवासिन्ये स्वाहा धूमां सदावतु ॐ ग्रन्थबीजरूपायै स्वाहा मां सर्वतोवतु इति ते कथितं विप्रा सर्वमन्त्राघविग्रहम् इदं विश्वजयं नाम कवचं ब्रह्मारूपकं पुरा श्रुतं धर्मवक्त्रात् पर्वते गन्धान्मदे तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवद् वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवद भूमौ कवचं धारयेत् सुधीः पंचलक्ष जपेनेव सिद्धं तो कवचं भवेत् यदि स्यात् सिद्ध कवचो बृहस्पति समो भवेत् महावाग्मी कवीन्द्रश्च त्रैलोक्य विजयी भवेत् शक्नोति सर्वं जेतुं स कवचस्य प्रभावतः इदं ते कण्वा शाखोक्तं कथितं कवचं मुने स्तोत्रं पूजा विधानं च ध्यानं वै वन्दनं तथा श्रीछिन्नमस्ता कवचं देव्युवाच कथिताश्छिन्नमस्ताया या विद्यासु गोपिताः त्वया नाथेन जीवेश श्रुताश्चाधिगता मया इदानीं श्रोतुमिच्छामि कवचं सर्वसूचितं त्रैलोक्यविजयं नाम कृपया कथ्यतां प्रभो भैरव उवाच शृणु वक्ष्यामि देवेशे सर्वदेव नमस्कृते त्रैलोक्यविजयं नाम कवचं सर्वमोहनं सर्वविद्यामयं साक्षात् सुरात् सुरविजयप्रदम् धारणात् पठनादेशस्त्रैलोक्य विजये भवुः ब्रह्मा नारायणो रुद्रो धारणात् पठनाद्यतः कर्ता पाता च संहर्ता भूनानां सुरेश्वरी न देयं परिशिष्येभ्यो भक्तेभ्योऽपि शेषतः देयं शिष्याय भक्ताय प्राणेभ्योऽप्यधिकाय च देव्याश्च छिन्नमस्तायाः कवचस्य च भैरवः ऋषिस्तु स्याद्विराट् छन्दो देवता छिन्नमस्तका त्रैलोक्य विजये मुक्ता विनियोगः प्रकीर्तितः हुंकारो मे शिरः पातो छिन्नमस्ता बलप्रदा ह्रां ह्रूं ऐं त्र्यक्षरी पातो भालं वक्त्रं दिगंबरा श्रीं ह्रीं ह्रूं ऐं दृशो पातो मुंडं कर्तिधरापि च सा विद्या प्रणवाद्यन्ता श्रुतियुग्मं सदावतु वज्रवैरोचनीये हुं फट स्वाहा च ध्रुवादिका घ्राणं पातु छिन्नमस्ता मुंडकत्रिविधारिणी श्रीमाया कूर्च वाग्वीजैर वज्रवैरोचनी हनुम ह्रूं फट स्वाहा महाविद्या षोडशी ब्रह्मरूपिणी स्वापर्ष्वणे वर्णिनी चा श्रीधारां पाययति मुदा वदनं सर्वदा पातो छिन्नमस्ता स्वशक्तिका मुंडकर्त्रिधरासक्ता साधकाभीष्टदायिनी
वर्णनी डाकिनी युक्ता सापि मामाभितोवतु रामाद्या पातु जिह्वां च लज्जाद्या पातु कंठकं ऊर्चाद्या हृदयं पातु वागाद्यास्तनयुग्मकं रमया पुटिता विद्या पार्श्वो पातु सुरेश्वरी मायया पुटिता पातु नाभिदेशे दिगंबरा कूर्चेण पुटिता देवी पृष्ठदेशे सदावतु वाग्बीज पुटिता चैषा मध्यम पातु सशक्तिका ईश्वरे कूर्च वाग्बीजैर्वज्रवैरोचनी हनूम हुं फट स्वाहा महाविद्या कोटि सूर्य समप्रभा छिन्नमस्ता सदा पाया दुर्युग्मं सशक्तिका ह्रीं ह्रों वर्णनी जानुं श्रीं ह्रीं च डाकिनी पदं सर्वविद्या स्थिता नित्या सर्वांगं मे सदावतु प्राच्यां पायादे कलिंगा योगिनी पावकेवतु डाकिनी दक्षिणे पातु श्री महाभैरवी च मां नैऋत्यां सततं पातु भैरवी पश्चिमोवतु इंद्राणी पातु वायव्ये सितांगे पातु चोत्तरे संहारिणी सदा पातु शिवकोणे सकर्त्रिका इत्यष्टक शक्तयः पान्तु दिग्विदिक्षु सकर्त्रिकाः क्रीं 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 पातु सा पूर्वं ह्रीं ह्रीं मां पातु पावके ह्रों ह्रों मां दक्षिणे पातु दक्षिणे कालिकावतु क्रीं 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 चैव नैऋत्यां ह्रीं ह्रीं च पश्चिमेवतु ह्रों ह्रों पातु मरुत्कोणे स्वाहा पातु सदोत्तरे महाकाली खड्गहस्तारक्षः कोणे सदावतु तारो मायावधुः कूर्चं फटकारो यं महामनुः खड्गकर्त्रीधरा तारा चोर्ध्वदेशं सदावतु ह्रीं स्त्रीं हुं फट् च पाताले मां पातु चैकजटा सती तारा तु सहिता खेव्यान् महानील सरस्वती इति ते कथितं देव्याः कवचं मन्त्रविग्रहं यद्धृत्वा पठनान् भीमः क्रोधाख्यो भैरवः स्मृतः सुरासुरमुनीन्द्राणां कर्ता हर्ता भवेत् स्वयं यस्याज्ञया मधुमती याति सा साधकालयं भूतिन्याद्याच्च डाकिन्यो यक्षिण्याद्याश्च खेचराः आज्ञां गृह्णन्ति तास्तस्य कवचस्य प्रसादतः एतदेवं परं ब्रह्म कवचं मन्मुखोदितं देवीमभ्यर्च्य गन्धाद्यैर्मूले नैव पठेत् सकृत संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात् ऊर्जे विलिखितं चैतद् गुटिकां काञ्चनस्थितां धारयेत् दक्षिणे बाहौ कण्ठे वा यदि वान्यतः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्यं वशमानयेत् तस्य गेहे वसेल्लक्ष्मीर्वाणी च वदनाम्बुजे ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रे यान्ति सौम्यताम् इदं कवचमज्ञात्वा यो भजेच्छिन्नमस्तकां सोऽपि शस्त्रप्रहारेण मृत्युमाप्नोति सत्वरम् ॐ अस्य श्री महालक्ष्मी कवचमन्त्रस्य ब्रह्मा ऋषिः गायत्री छन्दः महालक्ष्मीर्देवता महालक्ष्मी प्रीत्यर्थं जपे विनियोगः इंद्र उवाच समस्तकवचानां तो तेजस्वी कवचोत्तमम् आत्मरक्षणमारोग्यं सत्यं त्वं ब्रूहि गीस्पते श्रीगुरुरुवाच महालक्ष्म्यास्तु कवचं प्रवक्ष्यामि समासतः चतुर्दशसु लोकेषु रहस्यं ब्रह्मणोदितं ब्रह्म उवाच शिरो मे विष्णुपत्नी च ललाटममृतोद्भवा चक्षुषेषु विशालाक्षी श्रवणे सागराम्बुजा घ्राणं पातु वरारोहा जिह्वा माम्नाय रूपिणी मुखं पातु महालक्ष्मीः कंठं वैकुण्ठवासिनी स्कन्धौ मे जानकी पातु भुजौ भार्गवनन्दिनी बाहौ द्रविणी पातु करौ हरिवराङ्गना वक्षः पातु च श्रीर्देवी हृदयं हरिसुन्दरी कुक्षिं च वैष्णवी पातु नाभिं भुवनमातृका कटिं च पातु वाराही शक्तिनी देवदेवता ऊरू नारायणी पातु जानुनी चन्द्रसोदरी इंदिरा पातु जंघे मे पादौ भक्त नमस्कृता नखान् तेजस्विनी पातु सर्वांगं करुणामयी ब्रह्मणा लोकरक्षार्थं निर्मितं कवचं श्रियं ये पठन्ति महात्मानस्ते च धन्या जगत्त्रये कवचेनावृताङ्गनां जनानां जयदा सदा मातेव सर्वसुखदा भवत्वमरेश्वरी भूयः सिद्धिमवाप्नोति पूर्वोक्तं ब्रह्मणा स्वयं लक्ष्मीर्हरिप्रिया पद्मा एतन्नामत्रयं स्मरन् नामत्रयमिदं जप्त्वा स याति परमां श्रियं यः पठेत् स च धर्मात्मा सर्वान् कामान् वाप्नुयात्। श्री सरस्वती कवचं शृणुवत्स प्रवक्ष्यामि कवचं सर्वकामदं श्रुतिसारं श्रुतिसुखं श्रुत्युक्तं श्रुतिविपूजितम् उक्तं कृष्णेन गोलोके मह्यं वृन्दावने वने रासेश्वरेण विभुना रासे वैरासमण्डले
अतीव गोपनीयं च कल्पवृक्ष समं परम् अश्रुताद्भुत मंत्राणां समूहश्च समन्वितम् यद्धृत्वा पठनात् ब्रह्मन् बुद्धिमाश्च बृहस्पतिः यद्धृत्वा भगवान् शुक्रः सर्वदैत्येषु पूजितः पठनात् धारणात् गामी कवीन्द्रो वाल्मीको मुनिः स्वयंभुवो मनुश्चैव यद्धृत्वा सार्वपूजितः कणादो गौतमः कण्वः पाणिनिः शकटायनः ग्रन्थम चकार यद्धृत्वा दक्षः कात्यायन स्वयं धृत्वा वेद विभागं च पुराणान्यखिलानि च चकार लीला मात्रेण कृष्णद्वैपायनः स्वयं शातातपश्च संवर्तो वसिष्ठश्च पराशरः यद्धृत्वा पठनात् ग्रन्थं याज्ञवल्क्यश्चकारसः ऋष्यशृङ्गो भरद्वाजश्चास्तीरो देवलस्थला जयगेशव्योऽथ जाबालिर्यद्धृत्वा सर्वपूजितः कवचस्यास्य विप्रेन्द्र ऋषिरेष प्रजापतिः स्वयं बृहस्पतिश्छन्दो देवो रासेश्वरः प्रभुः सर्वतत्त्वपरिज्ञाने सर्वार्थेऽपि च साधने कवितासु च सर्वासु विनियोगः प्रकीर्तितः ओम ह्रीं सरस्वत्यै स्वाहा शिरो मे पातु सर्वतः श्रीं वाग्देवतायै स्वाहा भालं मे सर्वदावतु ओम सरस्वते स्वाहेति स्तोत्रं पातु निरन्तरम् ओम श्रीं ह्रीं भारते स्वाहा नेत्रियुग्मं सदावतु ओम ह्रीं वाग्वादिन्ये स्वाहा नासां मे सर्वदोवतु ह्रीं विद्याधिष्ठात्रि देव्ये स्वाहा स्तोत्रं सदावतु ओम श्रीं ह्रीं बाह्ये स्वाहेति दन्तपङ्क्ति सदावतु एमित्येकाक्षरो मन्त्रो मम कण्ठं सदावतु ओम श्रीं ह्रीं पातु मे ग्रीवां स्कन्दं मे श्रीं सदावतु श्रीं विद्याधिष्ठात्रि देव्ये स्वाहा वक्ष सदावतु ओम ह्रीं विद्यास्वरूपाये स्वाहा मे पातु नाभिकाम् ओम ह्रीं क्लीं वाण्ये स्वाहेति मम पृष्ठं सदावतु ओम सर्ववर्णात्मिकाये पादयुग्मं सदावतु ओम वागधिष्ठात्रि देव्ये सर्वांगं मे सदावतु ओम सर्वकंठवासिन्ये स्वाहा प्रच्यां सदावतु ओम ह्रीं जिह्वाग्रवासिन्ये स्वाहाग्निदिशि रक्षतु ओम ऐं ह्रीं श्रीं सरस्वत्यै बुधजनन्ये स्वाहा सततं मंत्रराजोऽयं दक्षिणे मां सदावतु ओम ह्रीं श्रीं त्र्यक्षरो मंत्रो नैऋत्यां मे सदावतु कविजिह्वाग्रवासिन्ये स्वाहा मां वारुणेवतु ओम सदंबकाये स्वाहा वायव्ये मां सदावतु ओम गद्यपद्यवासिन्ये स्वाहा मामुत्तरेवतु ओम सर्वशास्त्रवासिन्ये स्वाहेशान्यां सदावतु ओम ह्रीं सर्वपूजितायै स्वाहा चोर्दं सदावतु ओम ह्रीं पुस्तकवासिन्ये स्वाहा धूमां सदावतु ओम ग्रन्थबीजरूपायै स्वाहा मां सर्वतोवतु इति ते कथितं विप्रा सर्वमन्त्राघविग्रहम् इदं विश्वजयं नाम कवचं ब्रह्मारूपकं पुरा श्रुतं धर्मवक्त्रात् पर्वते गन्धान्मदे तव स्नेहान्मयाख्यातं प्रवक्तव्यं न कस्यचित् गुरुमभ्यर्च्य विधिवद् वस्त्रालङ्कारचन्दनैः प्रणम्य दण्डवद भूमौ कवचं धारयेत् सुधीः पंचलक्ष जपेनेव सिद्धं तो कवचं भवेत् यदि स्यात् सिद्ध कवचो बृहस्पति समो भवेत् महावाग्मी कवीन्द्रश्च त्रैलोक्य विजयी भवेत् शक्नोति सर्वं जेतुं स कवचस्य प्रभावतः इदं ते कण्वा शाखोक्तं कथितं कवचं मुने स्तोत्रं पूजा विधानं च ध्यानं वै वन्दनं तथा श्रीछिन्नमस्ता कवच देव्युवाच कथिताश्छिन्नमस्ताया या विद्यासु गोपिताः त्वया नाथेन जीवेश श्रुताश्चाधिगता मया इदानीं श्रोतुमिच्छामि कवचं सर्वसूचितं त्रैलोक्यविजयं नाम कृपया कथ्यतां प्रभो भैरव उवाच शृणु वक्ष्यामि देवेशे सर्वदेव नमस्कृते त्रैलोक्यविजयं नाम कवचं सर्वमोहनं सर्वविद्यामयं साक्षात् सुरात् सुरविजयप्रदम् धारणात् पठनादेशस्त्रैलोक्य विजये भवुः ब्रह्मा नारायणो रुद्रो धारणात् पठनाद्यतः कर्ता पाता च संहर्ता भूनानां सुरेश्वरी न देयं परिशिष्येभ्यो भक्तेभ्योऽपि शेषतः देयं शिष्याय भक्ताय प्राणेभ्योऽप्यधिकाय च देव्याश्च छिन्नमस्तायाः कवचस्य च भैरवः ऋषिस्तोष्याद्विराट छन्दो देवता छिन्नमस्तका त्रैलोक्य विजये मुक्ता विनियोगः प्रकीर्तितः हुंकारो मे शिरः पातो छिन्नमस्ता बलप्रदा ह्रां ह्रूं ऐं त्र्यक्षरे पातो भालं वक्त्रं दिगंबरा श्रीं ह्रीं ह्रूं ऐं दृशौ पातो मुंडं कर्तिधरापि च
सा विद्या प्रणवाद्यन्ता श्रुतियुग्मं सदावतु वज्रवैरोचनीये हुं फट स्वाहा च ध्रुवादिका घ्राणं पातु छिन्नमस्ता मुण्डकत्रिविधारिणी श्रीमाया कूर्च वाग्बीजैर् वज्रवैरोचनी हनुम ह्रूं फट स्वाहा महाविद्या षोडशी ब्रह्मरूपिणी स्वापर्ष्वणे वर्णिनी चा श्रीधारां पाययति मुदा वदनं सर्वदा पातो छिन्नमस्ता स्वशक्तिका मुण्डकर्त्रिधरासक्ता साधकाभीष्टदायिनी वर्णिनी डाकिनी युक्ता सापि मामाभितोवतु रामाद्या पातु जिह्वां च लज्जाद्या पातु कण्ठकम् ऊर्चाद्या हृदयं पातु वागाद्यास्तनयुग्मकं रमया पुटिता विद्या पार्श्वो पातु सुरेश्वरी मायया पुटिता पातु नाभिदेशे दिगंबरा कूर्चेण पुटिता देवी पृष्ठदेशे सदावतु वाग्बीज पुटिता चैषा मध्यम पातु सशक्तिका ईश्वरी कूर्च वाग्बीजैर्वज्रवैरोचनी हनूम हुं फट स्वाहा महाविद्या कोटि सूर्य समप्रभा छिन्नमस्ता सदा पाया दुर्युग्मं सशक्तिका ह्रीं ह्रूं वर्णनी जानुं श्रीं ह्रीं च डाकिनी पदं सर्वविद्या स्थिता नित्या सर्वांगं मे सदावतु प्राच्यां पायादे कलिंगा योगिनी पावकेवतु डाकिनी दक्षिणे पातु श्री महाभैरवी च मां नैऋत्यां सततं पातु भैरवी पश्चिमोवतु इंद्राणी पातु वायव्ये सितांगे पातु चोत्तरे संहारिणी सदा पातु शिवकोणे सकर्त्रिका इत्यष्टक शक्तयः पान्तु दिग्विदिक्षु सकर्त्रिकाः क्रीं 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 पातु सा पूर्वं ह्रीं ह्रीं मां पातु पावके ह्रूं ह्रूं मां दक्षिणे पातु दक्षिणे कालिकावतु क्रीं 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 चैव नैऋत्यां ह्रीं ह्रीं च पश्चिमेवतु ह्रूं ह्रूं पातु मरुत्कोणे स्वाहा पातु सदोत्तरे महाकाली खड्गहस्तारक्षः कोणे सदावतु तारो मायावधुः कूर्चं फटकारो यं महामनुः खड्गकर्त्रीधरा तारा चोर्ध्वदेशं सदावतु ह्रीं स्त्रीं हुं फट च पाताले मां पातु चैकजटा सती तारा तु सहिता खेव्यान् महानील सरस्वती इति ते कथितं देव्याः कवचं मन्त्रविग्रहं यद्धृत्वा पठनान् भीमः क्रोधाख्यो भैरवः स्मृतः सुरासुरमुनीन्द्राणां कर्ता हर्ता भवेत् स्वयं यस्याज्ञया मधुमती याति सा साधकालयम् भूतिन्याद्याच्च डाकिन्यो यक्षिण्याद्याश्च खेचराः आज्ञां गृह्णन्ति तास्तस्य कवचस्य प्रसादतः एतदेवं परं ब्रह्म कवचं मन्मुखोदितं देवीमभ्यर्च्य गन्धाद्यैर्मूले नैव पठेत् सकृत संवत्सरकृतायास्तु पूजायाः फलमाप्नुयात् ऊर्जे विलिखितं चैतद् गुटिकां काञ्चनस्थितां धारयेत् दक्षिणे बाहो कण्ठे वा यदि वान्यतः सर्वैश्वर्ययुतो भूत्वा त्रैलोक्यं वशमानयेत् तस्य गेहे वसेल्लक्ष्मीर्वाणी च वदनाम्बुजे ब्रह्मास्त्रादीनि शस्त्राणि तद्गात्रे यान्ति सौम्यताम् इदं कवचमज्ञात्वा यो भजेच्छिन्नमस्तकां सोऽपि शस्त्रप्रहारेण मृत्युमाप्नोति सत्वरम्।